भजे समीरनन्दनं सुभक्तचित्तरञ्जनं दिनेशरूपभक्षकं समस्तभक्तरक्षकं सुकण्ठकार्यसाधकं विपक्षपक्षबाधकं समुद्रपारगामिनं नमामि सिद्धकामिनम् सुशङ्कितं सुकण्ठभुक्तवान्नियोहितं वचस्त्वमाशु धैर्यमाश्रयात्र भूभयं कदापि न इति प्लवङ्गनाथ भाषितं निशम्य वानराधिनाथ आपशं तदा स रामदूत आश्रयः सुदीर्घबाहुलोचनेन पुच्छगुच्छशोभिना भुजद्वयेन सोदरीं निजां सयुग्ममास्थितं कृतौ हि कोसलाधिपौ कपीशराजसन्निधौ विदेहजेष लक्ष्मणौ समे शिवं करोत्वरम् सुशब्दशास्त्रपारगं विलोक्य रामचन्द्रमा कपीशनाथ सेवकं समस्तनीतिमार्गमं प्रशस्य लक्ष्मणं प्रति प्रलम्बबाहुभूषितः कपीन्द्रसख्यमाकरोत् स्वकार्यसाधकं प्रभु प्रचण्डवेगधारिणं नगेन्द्रगर्वहारिणं हणीशमातृगर्वरुद्रुशास्य वासनाशकृत् विभीषणेन सख्यकृत् विदेहजातितापरुत् सुकण्ठकार्यसाधकं नमामि यातुघातकम् नमामि पुष्पमौलिनं सुवर्णवर्णधारिणं गदायुधेन भूषितं किरीटकुण्डलान्वितं सुगुच्छगुच्छतुच्छलङ्कदाहकं सुनायकं विपक्षपक्षराक्षसेन्द्र सर्ववंशनाशकम् रघूत्तमस्य सेवकं नमामि लक्ष्मणप्रियं दिनेशवंशभूषणस्य मुद्रिका प्रदर्शकं विदेहजातिशोकतापहारिणं प्रहारिणं सुसूक्ष्मरूपधारिणं नमामि दीर्घरूपिणम् नभस्वदात्मजेन भास्वता त्वया कृतामः सहायताय याद्वयोर्हितं यभूत् स्वकृत्यतः सुकण्ठापतारकं रघुत्तमो विदेहजां निपात्यवालिनं प्रभुस्ततो दशाननं खलम् इमं स्तवं कुजेन्हियः पठेत् सुचेतसा नरः कपीशनाथ सेवको भुनक्ति सर्वसम्पदः लवङ्गराजसत्कृपा कटाक्षभाजनः सदा न शत्रुतो भयं भवेत् कदापि तस्य नो स्त्रिः कदापि तस्य नो स्त्रिः कदापि तस्य नो स्त्रिः